अथ द्वितीयोऽध्यायः। नारद उवाच वृथा खेदयसे बाले अहो चिन्तातुराकदम् श्रीकृष्णचरणाम्भोजं स्मरतु दुःखं गमिष्यति। द्रौपदी च परित्राता येन कौरवकस्मलात् पालिता गोपसुन्दर्यः स कृष्ण क्वाविनो गतः। त्वं तु भक्तिप्रिया तस्य सततं प्राणदोधिका त्वया कुतस्तु भगवान् याति नीच गृहेष्वभिः। सत्यादित्रियुगे बोधवैराग्यो मुक्तिसाधकौ कलौ तु केवला भक्तिः ब्रह्मसायुज्यकारिणी। इति निश्चित्य चिद्रूपक सद्रूपां त्वां ससर्जक परमानन्दचिन्मूर्तिः सुन्दरीं कृष्णवल्लभां। बद्ध्वाञ्जलिं त्वया पृष्टं किं करोमीति चैकदा त्वां तदा ज्ञापय कृष्णो मद्भक्तान् पोषयेति च। अङ्गीकृतं त्वया तद्वै प्रसन्नो अभूद्धरिस्तदा मुक्तिं दासीं ददौ तुभ्यं ज्ञानवैराग्यकाविमौ। पोषणं स्वेन रूपेण वैकुण्ठे त्वं करोषि च भूमौ बन्धविमोचाय छायारूपं त्वया कृतं। मुक्तिं ज्ञानं विरक्तिं च सह कृत्वा गदा भुवि कृतादिद्वापरस्यान्तं महानन्देन संस्थिता। फलौ मुक्तिक्षयं प्राप्ता पाखण्डामय पीडिता त्वयाज्ञया गदा शीघ्रं वैकुण्ठं पुनरेव सा। स्मृता मया विचात्रैव मुक्तिरायाति याति च पुत्रीकृत्य त्वयेमौ च पार्श्वे स्वस्यैव रक्षितौ। उमेशादकलौ मन्दौ वृद्धौ जातौ सुतौ तव तदा विचिन्तामुञ्जत्वम् उपायं चिन्तयाम्यहम्। कलिना सदृशः कोऽपि युगो नास्ति वरानने तस्मिन् स्वां स्थापयिष्यामि गेहे गेहे जने जने। अन्यधर्मान् तिरस्कृत्य पुरस्कृत्य महोत्सवान् तदा नायं हरेर्दासो लोके त्वां न प्रवर्तये। त्वदन्विताश्च ये जीवा भविष्यन्ति कलाविह पापिनो विगमिष्यन्ति निर्भयं कृष्णमन्दिरम्। येषां चित्ते वसेत् भक्तिः सर्वदा प्रेमरूपिणी न ते पश्यन्ति कीनाशं स्वप्नेऽप्यमलमूर्तयः। न प्रेतो न पिशाचो वा राक्षसो वा सुरोऽपि वा भक्तियुक्तमनस्कानां स्पर्शनेन प्रभुर्भवेत्। न तपोभिर्न वेदैश्च न ज्ञानेनापि कर्मणा हरिर्विश्वाभ्यते भक्त्या प्रमाणं तत्र गोपिकाः। नृणां जन्म सहस्रेण भक्तौ प्रीतिर्हि जायते कलौ भक्तिः भक्त्या कृष्णपुरस्थितः। भक्तिद्रोगकरा ये च ते सीदन्ति जगत्त्रये दुर्वासा दुःखमापन्नः पुरा भक्तविनिन्दकः। अलं मृदैरलं तीर्थैः अलं योगैरलं मखैः अलं ज्ञानकथालाभैः मुक्तिरेकैव भुक्तिदा। स्नुवच इति नारदनिर्णीतं स्वमाहात्म्यं निशम्यस सर्वाङ्गपुष्टिसंयुक्ता नारदं वाक्यमब्रवीत्। भक्तिरुवाच अहो नारद धन्योऽसि प्रीतिस्ते मयि निश्चला न कदाचित् विमुञ्जामि चित्ते स्थास्यामि सर्वदा। कृपालुना त्वया साधो मद्बाधाध्वंसिताक्षणा पुत्रयो चेतना नास्ति ततो बोधय बोधय। सुदुवाच तस्यावचः समाकर्ण्य कारुण्यं नारदो गतः तयोर्बोधनमारेभे कराग्रेण विमर्दयन्। मुखं संयोज्य कर्णान्ते शब्दमुच्चैः समुच्चरन् ज्ञानप्रबुध्यतां शीघ्रं ते वैराग्यप्रबुध्यताम्। वेदान्तघोषैश्च गीतापाठैर्मुहुर्मुहुः बोध्यमानौ तदा तेन कथञ्चिच्चोदितौ बलात्। नेत्रैरनवलोकन्तौ जृम्बन्तौ सारसावुभौ भगवत्परितो प्रायः
शुष्ककाटसमाङ्गको शुक्षामौ तौ निरीक्ष्यैव पुनः स्वापपरायणौ ऋषिचिन्तापरो जातः किं विधेयं मयेति च अहो निद्रा कथं याति वृद्धत्वं च महत्तरं चिन्तयन्निधि गोविन्दं स्मारयामास भार्गव व्योमवाणी तदैवाभूत् महर्षे खिद्यतामिति उद्यमः सफलस्तेयं भविष्यति न संशयः एतदर्थं तु सत्कर्म सुरक्षेत्वं समाचर तत्ते कर्माभिदास्यन्ति साधवः साधुभूषणाः सत्कर्माणि ते तस्मिन् सनिद्रा वृद्धतानयोः गमिष्यति क्षणात् भक्तिः सर्वदा प्रसरिष्यति इत्याकाशवचः स्पष्टं तत्सर्वैरपि विश्रुतं नारदो विस्मयं देवे नेदं ज्ञातमिति ब्रुवन् नारद उवाच अनया आकाशवाण्यापि गोप्यत्वेन निरूपितम् किं वा तत्साधनं कार्यं येन कार्यं भवेत् तयोः भविष्यन्ति सन्दस्ते कथं दास्यन्ति साधनं मयात्र किं प्रकर्तव्यं यदुक्तं व्योमभाषया सुतोवाच तत्र द्वावपि संस्थाप्य निर्गतो नारदो मुनिः तीर्थं तीर्थं विनिष्क्रम्य पृच्छन्मार्गे मुनीश्वरान् वृत्तान्तः श्रूयते सर्वैः किञ्चिन्निश्चित्य रोचते असाध्यं केचन प्रोजुः दुर्ज्ञेयमिति चापरे मूकीभूतास्तदान्येतो कियन्तस्तु पलायिताः हाहाकारो महानासीत् त्रैलोक्ये विस्मयावगतः वेदान्तघोषैश्च गीतापाठैः बोधितं भक्तिज्ञानविरागाणां नोदलिष्टत्रिगम्यता उपायो नावरोऽस्तीति कर्णे कर्णे अजभञ्जनाः योगिना नारदेनापि स्वयं न ज्ञायते तु यत् तत्कथं शक्यते वक्तुम् इतरैः मानुषैः एवं ऋषिगणैर्विष्टैः निर्णीयोक्तं दुरासदम् ततश्चिन्तातुरः बदरीवनमागतः तपश्चरामि चात्रेति तदर्थं कृतनिश्चयः तावद्दलस्य पुरतः सनकादीन् मुनीश्वरान् कोटिसूर्यसमाभासान् उवाच मुनिसत्तमः नारद उवाच इदानीं भूरि भाग्येन भवद्भिः सङ्गमोऽभवत् कुमारा ब्रुवतां शीघ्रं कृपां कृत्वा ममोपरि भवन्तो योगिनः सर्वे बुद्धिमन्तो बहुश्रुताः पञ्चकायन संयुक्ताः पूर्वेषामपि पूर्वजाः सदा वैकुण्ठनिलयाः हरिकीर्तनतत्पराः लीलामृतरसोन्मत्ताः कदा मात्रैकजीविनः हरिशरणमेवं हि नित्यं येषां मुखे वचः अधःकालसमाविष्टा जरायुष्मान् न बाधते येषां भ्रूभङ्गमात्रेण द्वारपालौ हरे पुरा भूमौ निपतितौ सद्यो यत्कृपादपुरं गतौ अहो भाग्यस्य योगेन दर्शनं भवताः अनुग्रहस्तु कर्तव्यो मयि दीनेनया परैः अशरीरगिरोक्तं यत् तत् किं चादनमुच्यता अनुष्ठेयं कथं तावत् प्रब्रुवन्तु सविस्तरम् भक्तिज्ञानविरागाणां सुखमुत्पद्यते गतं स्थापनं सर्ववर्णेषु प्रेमपूर्वं प्रयत्नतः कुमारावुचुः मा चिन्तां कुरुते वर्षे हर्षं चित्ते समावक उपाय सुखसाध्योऽत्र वर्तते पूर्व एव हि अहो नारदधन्योऽसि विरक्तानां शिरोमणि सदा श्रीकृष्णदासानाम् अग्रणीयोगभास्करः त्वयि चित्रं न मन्तव्यं भक्त्यर्थमनुवर्तिनि हठते कृष्णदासस्य भक्ते संस्थापना सदा ऋषिभिर्भगवो लोके पन्था प्रकटीकृताः श्रमसाध्यास्ते सर्वे प्रायः स्वर्गबलप्रदाः वैकुण्ठसाधक पन्था सदुगोप्यो हि वर्तते तस्योपदेष्टा पुरुषः प्रायो भाग्येन लभ्यते सत्कर्म तव निर्दिष्टं व्योमवाचा तु यत्पुरा
तदुच्यते शृण्वस्वाद्य चिरचित्तप्रसन्नति द्रव्ययज्ञास्तपो यज्ञा योगयज्ञास्तदा परे स्वाध्यायज्ञानयज्ञाश्च ते तु कर्मविसूचकाः सत्कर्मसूचको नूनं ज्ञानयज्ञस्मृतो बुधैः श्रीमद्भागवतालापः सद्गीरशुभादिभिः भक्तिज्ञानविरागाणां तत्घोषेण बलं महत् व्रजिष्यति द्वयो कष्टं सुखं भक्तेर्भविष्यति प्रलयं निगमिष्यन्ति श्रीमद्भागवतध्वनेः कले दोषायिमे सर्वे सिंहशब्दावृता इव ज्ञानवैराग्यसंयुक्ता भक्तिप्रेमरसावका प्रतिगेहं प्रतिजनं ततः क्रीडां करिष्यति उवाच वेदवेदान्तघोषैश्च गीतापाठैः प्रबोधितं भक्तिज्ञानविरागाणां मोदविष्टत्रिकं यथा श्रीमद्भागवतालापात् तत्कथं बोधमेष्यति तत्कथासु तु वेदार्थक श्लोके श्लोके पदे पदे चिन्तन्तु संशयं हीनं भवन्तो अमोघदर्शनाः विलम्बो नात्र कर्तव्यः शरणागतवत्सलाः कुमारावुषु वेदोपनिषदां साराः जाता भागवती कथा अत्युत्तमा तदोपाधि पृथग्भूता फलाकृतिः आमूलाग्रं रसस्तिष्ठन् आस्तेन स्वाद्यते यदा स्वभूयः संवृतग्भूतः परे विश्वमनोहरः यथा दुग्धे स्थितं सर्पिः न स्वादायोपकल्पते पृथग्भूतं हि तद्गव्यं देवानां रसवर्धनम् इक्षूणामानद्यान्तं शर्करा व्याप्य तिष्ठति पृथग्भूता च सामिष्टा तथा भागवती कथा इदं भागवतं नाम पुराणं ब्रह्मसंहितं भक्तिज्ञानविरागाणां स्थापनाय प्रकाशितं वेदान्तवेदसुस्सागे गीताया अपि कर्तरि परितापवति व्यासे मुह्यत्यज्ञानसागरे तदा त्वया पुरा प्रोक्तं चतुश्लोकसमन्वितं तदीयश्रवणात् सद्यो निर्बाधो बादरायणः तत्र ते विस्मयज्ञेन यदा प्रश्नकरो भवान् श्रीमद्भागवतं श्राव्यं शोकदुःखविनाशनम् नारद उवाच यद्दर्शनं च विनिहन्त्यशुभानि सद्यः श्रेयस्तनोति भवदुःखदवार्तितानां निःशेषशेषमुखगीतकथैकपानाः प्रेमप्रकाशकृतये शरणं गतोऽस्मि भाग्योदयेन बहुजन्म समार्जितेन सत्सङ्गमं च लभते पुरुषो यदा वै अज्ञानहेतुकृतमोहमदान्धकारनाशं विधाय वितदोदयते विवेकः श्रीहरये नमः श्रीहरये नमः श्रीहरये नमः गोपिका जीवनस्मरणं गोविन्द गोविन्द इति श्रीपद्मपुराणे उत्तरखण्डे श्रीमद्भागवतमाहात्म्ये कुमारनारदसंवादो नाम द्वितीयोऽध्यायः।